गुरुभ्यो नमः। हरि ओम। ओम गुरुब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। ओम गणानां त्वा गणपादिज्ञो हवामहे प्रियाणां त्वा प्रियपादिज्ञो हवामहे निधीनां त्वा निधिपतिज्ञो हवामहे वसो मम प्रणो यच्छत्वर्यमा प्रपूषा प्रसरस्वती प्रवाग्देवी दादातु नः अर्यमणं बृहस्पतिमिन्द्रं दानायजोदय वाचं विष्णज्ञो सरस्वतीज्ञो सवितारं च वाजिनं पावकानः सरस्वती वाजेभिर्वाजिनीवती यज्ञं वष्टुधिया वासुः। ॐ उदीरतामपार उत्परास उन्मध्यमाः पितरः सोम्यासाः असूय एजुराभृकारो दज्ञास्तेनो बन्तु पितरो हवेषु त्वग्गो सोमप्रचीकितो मनीषा त्वग्गो रजिष्ठमनो नेषि पन्थां तव प्रणीति पितरो न इन्दो देवेषु रत्नामभजन्त धीराः त्वया हिनः पितरः सोमपूर्वे कर्माणि चक्रुः पावमानधीराः वन्वन्नवातः परिधिग्नोरपोर्नुवीरेभिरश्वैर्मघवा भवानः त्वग्नो सोमपितृभिः संविधानोऽनुद्यावा पृथिवी आतातन्था तस्मै ईत इन्दो हविषा विधेम वयग्गुस्याम पतायोरयीणां बर्हिषदाः पितर ऊत्यर्वागिमावो हव्या चाकृमाजुषध्वं त आगता वासा सन्तामेनाथा नश्यंयोरारपो दाधाता उपाहूताः पितरः सोम्यासो बर्हिष्येषु निधिषु प्रियेषु त आगामन्तु त इह स्रोबन्त्वधिब्रुवन्तु ते बन्त्वस्मान् आहं पितॄन्सु विदत्रां अवेत्सिनपातं च विक्रमानं च विष्णो बर्हिषदो ये स्वधया आसुतस्य भजन्त पित्वस्त इहागामिष्ठाः अग्निष्वात्ताः पितर एह गच्छदः सदः सदः सदत सुप्रणीतयः अत्ता हविज्ञोषि प्रयातानि बर्हिष्यथा रयज्ञो सर्वा वीरन्दधातना आयन्तनः पितरः सोम्यासो अग्निष्वात्ताः पतिभिर्देवयानैः अस्मिन् यज्ञे स्वधया मदन्तोऽधिब्रुवन्तु ते एवन्त्वस्मान् ये अग्निष्वात्ता ये अनग्निष्वात्ता मध्ये दिवस्वधया मादयन्ते तेभ्यः स्वरालसूनीतिमेतां याथा वशन्तन्वं कल्पयाति अग्निष्वात्तान् ऋतुमतो हवामहे नाराजज्ञोषे सोम पेथञ्य आसुः तेनो विप्रासस्व हवा भवन्तु वयज्ञस्याम पतायोरयीणाम् आच्याजानो दक्षिणशो निषद्येवं यज्ञमभिगृह्णीत विश्वे माहिज्ञो ज्येष्ठपितरः केनाचिन्नो यद्वागः पुरुषताकराम आसीनासो अरुणीनामुपस्थेर्यन्धत्तदासुषे मर्त्याय पुत्रेभ्यः पितरस्तस्य वस्वः प्रयच्छत त इहोर्जं दधाता यमग्ने कव्यवाहनत्वञ्चन्मन्यासेर्यं तन्नो गीर्भिश्रवाय्यं देवत्रापानयायुजं यो अग्निः कव्यवाहनः पितॄन्यच्छादृता वृधाः प्रेदु हव्यानि वोचति देवेभ्यश्च पितृभ्यः त्वमग्न ईलितो जातवेदो वाढव्यानि सुरभीणि कृत्वी प्रादाः पितृभ्यः स्वधयाते अच्छन्नद्धित्वं देव प्रयाता हविज्ञोषि इदं पितृभ्यो नमो अस्त्वद्य ये पूर्वासो य उपारास ईयुः ये पार्थिवे रजस्या निषत्ता ये वा नूनग्नो सुवृजनासु विक्षु ये चेह पितरो ये चिनेहयाग्गुश्च विद्मयां ओचन प्राविद्मा त्वं वेत्थयति तेजात वेदस्वदाभिर्यज्ञज्ञो सुकृतञ्जुषस्व अथा यथा नः पितरः परास प्रत्नासो अग्न अर्धमासुषाणाः शुचिदायन्दीधीतिमुग्धशासच्छामा भिन्दन्तो अरुणेरपौरन् उशन्तस्त्वा निधीमः श्विषन्तः समीधीमहि उशन्नु शत आवाह पितॄन् हविषे अत्तावे
अपां फेनेन नमोचे शिरा इन्द्रोदावर्तयः विश्वाय दजाय स्पृधाः सोमो राजा मृतज्ञो सतरो जेशेनाजहान्मृत्युम् अर्थेन सत्यमिन्द्रियं विपानज्ञो शुक्रमन्धास इन्द्रस्येन्द्रियमिदं पयोमृतं मधु अद्भ्यक्षेरं व्यापिबत्कृङ्गाङ्गिरसो धिया अर्थेन सत्यमिन्द्रियं विपानज्ञो शुक्रमन्धास इन्द्रस्येन्द्रियमिदं पयोमृतं मधु सोमामद्भ्यो व्यापिबच्छन्दासा हग्नो सस्सूचिषतु अर्थेन सत्यमिन्द्रियं विपानज्ञो शुक्रमन्धास इन्द्रस्येन्द्रियमिदं पयोमृतं मधु अन्नात्परिश्रुतो रसं ब्रह्मणा व्यापितक्षत्रं पयस्वामं प्रजापातिः अर्थेन सत्यमिन्द्रियं विपानज्ञो शुक्रमन्धास इन्द्रस्येन्द्रियमिदं पयोमृतं मधु रेतो मूत्रं विजाहाति योनिं प्रविशदिन्द्रियं गर्भो जरायुनावृत उल्बं जहाति जन्माना अर्थेन सत्यमिन्द्रियं विपानज्ञो शुक्रमन्धास इन्द्रस्येन्द्रियमिदं पयोमृतं मधु दृष्ट्वा रूपे व्याकारोत्सत्यानृते प्रजापतिः अश्रद्धामृते दादाच्छ्रद्धाग्नो सत्ये प्रजापतिः अर्थेन सत्यमिन्द्रियं विपानज्ञो शुक्रमन्धास इन्द्रस्येन्द्रियमिदं पयोमृतं मधु वेदेन रूपे व्यापिबत्सुता सुतौ प्रजापतिः अर्थेन सत्यमिन्द्रियं विपानज्ञो शुक्रमन्धास इन्द्रस्येन्द्रियमिदं पयोमृतं मधु दृष्ट्वा पारिश्रुतो रसज्ञो शुक्रेण शुक्रं व्यापिबत्पयस्वामं प्रजापतिः अर्थेन सत्यमिन्द्रियं विपानज्ञो शुक्रमन्धास इन्द्रस्येन्द्रियमिदं पयोमृतं मधु शीशेन तन्त्रं मनसा मनीषिणा ऊर्णा सूत्रेण कवयो वयन्ति अश्विना यज्ञज्ञो साविता सरस्वतीन्द्रस्य रूपं वरुणोऽभिषज्यन् तदस्य रूपममृतज्ञो शचीभिस्तिस्रो दादुर्देवता सज्ञोरराणाः लोमा निजष्पैर्बहुधारतोक्माभिस्त्वगस्य माज्ञो समाभवण्डलाजाः तदश्विना भिषजा रुद्रवर्तनी सरस्वती वयदिपेशो अन्तारम् अस्थिमज्जानं मासारैः कारोतरेण दधातो गवान् त्वची सरस्वती मनासापेशलं वसुना सत्याभ्यां वयति दर्शतं वपुः रसं परिश्रुता नरोहीतन्नग्नहृद्येरस्तसारन्नवेम पयासा शुक्रममृतं जनित्रज्ञो सुराया मूत्रा जनयन्तरेताः अपामादिन्दुर्मतिं बाधामाना ऊवध्यं वातज्ञो सब्वन्तदारात् इन्द्रस्सुत्रामाहृदायेन सत्यं पुरोलासेन सविता जाजाना यकृत्क्लोमानं वरुणाभिषज्यन्मतस्ने वायव्यैर्नमीनाति वित्तम् आन्त्राणि स्थालीर्मधुपिन्वामानागुदाः पात्राणि सुदुघानधेनुः श्येनस्य पत्रन्न प्लेहा शचीभिरासन्नीराभिरुदरन्नमाता कुम्भो वा निष्ठुर्जानता शचीभिर्यस्मिन्नग्रे योऽन्याङ्गर्भो अन्तः प्लाशिर्व्यक्तः शतधार उत्सो दुहेन कुम्भी स्वधां पितृभ्यः मुखज्ञो सदस्य शिर इत्सतेन जिह्वा पवित्रामश्विनासन् सरस्वती चप्पन्नपायुर्भिषगस्य बालो वस्तिर्नशेपो हरासातरश्वी अश्विभ्याञ्चक्षुरमृतङ्ग्रहाभ्याञ्छागेन तेजो हविषा श्रुतेन पक्ष्मानि गोधूमैः कुबालैरुतानि पेशो न शुक्रमसीतं वसाते अविर्नमेषो न वीर्याय प्राणस्य पन्था अमृतोग्रहाभ्यां सरस्वत्युपवाकैर्व्यानन्नस्यानि बर्हिर्बदारैर्जजाना इन्द्रस्य रूपं रोषभो बलाय कर्णाभ्याग्श्रोत्रामृतङ्ग्रहाभ्यां यवान बर्हिर्भ्रुविकेशाराणि कर्कन्धो यज्ञे मधोसारगं मुखातु आत्मन्नुपस्थेन वृकस्य लोममुखे श्मश्रूणि नव्याघ्रलोमा केशानशीर्षन्यशासे श्रियीशिखा सिग्गुहस्य लोमत्विषीरिन्द्रियाणि
अंगान्यात्मन्भिषजातदश्विनात्मानमङ्गैः समाधात् सरस्वती इंद्रस्य रूपज्ञो शतमानमायुश्चन्द्रेण ज्योति रमृतं दधानाः सरस्वती योऽन्याङ्गर्भामन्तरश्विभ्यां पत्नी सुकृतं बिभर्ति अपाज्ञरसेन वरो नो न धाम्नेन्द्रग्युश्रियै जनयन् अप्सुराजा तेजः पशूनाग्नो हविरिन्द्रियावत् परिसृता पयासा सारघं मधु अश्विभ्यां दुग्धं भिषजा सरस्वत्या सुता सुताभ्याममृतस्वम इन्दुः हरिः ओम्।